श्री आदित्य हृदय स्तोत्रम्। ओम अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्री अगस्त ऋषिः अनुष्टुप छंदः श्री आदित्य हृदय भूतो भगवान ब्रह्मा देवता। ओम बीजं रश्मिमतिरेति शक्तिः। ओम तत्सवितुरित्यादि गायत्री कीलकं निरस्ता शेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः अथ ऋषियाद्विन्यासः। ओम अगस्त ऋषये नमः शिरसि अनुष्टुप छंदसे नमः मुखे आदित्य हृदय भूत ब्रह्म देवताये नमः हृदि। ओम बीजाय नमः गुह्ये। ओम रश्मिमते शक्तये नमः पादयो। ओम तत्सवितुरित्यादि गायत्री कीलकाय नमः नाभौ। विनियोगाय नमः सर्वांगे अध करन्यासः। ओम रश्मिमते अंगुष्ठाभ्यां नमः। ओम समुद्यते तर्जनीभ्यां नमः। ओम देवासुर नमस्कृताय मध्यमाभ्यां नमः। ओम व्यवस्वते अनामिकाभ्यां नमः। ओम भास्कराय कनिष्ठिकाभ्यां नमः। ओम भुवनेश्वराय करतलकरपृष्ठाभ्यां नमः अध हृद्यां षडन्यासः। ओम रश्मिमते हृदयाय नमः। ओम समुद्यते शिरसे स्वाहा। ओम देवासुर नमस्कृताय शिखाये वषड। ओम विवस्वते कवचाय हुम्। ओम भास्कराय नेत्रत्रयाय वषड। ओम भुवनेश्वराय अस्त्राय फड। ततो युद्ध परिश्रांतं समरे चिंतया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतस्य समागम्य दृष्टुमभ्यागतो रणम् उपागम्याब्रवीद्राम मगस्तु भगवान् ऋषिः। राम राम महाबाहु शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्स समरे विजयस्यसि। आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विभस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यसनो मरुतो मनुः वायुर्वाहिनिः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्व सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डन् सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिति पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखयजुः सामपारगः धनवृष्टिरपामित्रो विन्धिवीथि प्लवङ्गमः आतपे मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा
रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणां मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय भद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामेकराभाय वहनये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एषारभिः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव ओजस्विनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहु रावणं त्वां वधिष्यसि एवमुक्ता तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यां प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमात् सर्वयत्नेन महता वधे तस्य धृतो भवात् अधरविर्वदन् निरीक्ष रामं मुदितमना परमं प्रहस्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्रीसूर्यस्तवराजस्तोत्रम् ॐ श्रीसूर्यस्तवराजस्तोत्रस्य श्रीवसिष्ठऋषिः अनुष्टुप् छन्दः श्रीसूर्यो देवता सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाढ्मी पुष्पसङ्काशं पद्मादिभिः अलङ्कृतम् ॐ विकर्तनो विवस्वाश्च मार्ताण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः शैव शुचिः सप्ताश्ववाहनः गभस्त्यहस्तो ब्रन्धस्य सर्वदेव नमस्कृतः एकविंशति इत्येषा स्तव इष्टः सदा मम श्रीः आरोग्यकरः शैव धनवृद्धि यशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः यः एतेन महाबाहु द्विसन्धिस्थिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव
मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः एकजप्यस्य होमस्य सन्ध्योपासनमेव च बलिमन्त्रो अर्घमन्त्रस्य धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र कृष्णतनयं तत्रैवान्तरधीयत साम्बुस्तवराजेन स्तुत्वा सप्तास्ववाहनः भूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद् विमुक्तवान् ॐ विकर्तनाय नमः ॐ विवस्वानाय नमः ॐ मार्ताण्डाय नमः ॐ भास्कराय नमः ॐ रवये नमः ॐ लोकप्रकाशकाय नमः ॐ श्रीमते नमः ॐ लोकचक्षुषे नमः ॐ ग्रहेश्वराय नमः ॐ लोकसाक्षिण्ये नमः ॐ त्रिलोकेशाय नमः ॐ कर्ताय नमः ॐ हर्ताय नमः ॐ तमिस्रहाय नमः ॐ तपनाय नमः ॐ तापनाय नमः ॐ शुचये नमः ॐ सप्तास्वाहनाय नमः ॐ गभस्त्यहस्ताय नमः ॐ ब्रह्मणे नमः ॐ सर्वदेव नमस्कृताय नमः श्री आदित्यकवचम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहेश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तासु नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सिक्किणी गुरु पातु शिरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु मार्ताण्डो गलं पातु दिशांपतिः पादो ब्रन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पदे अयातयामं तं कश्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामि विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं
पवित्रं पापनाशनं यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य दृष्टुमभ्यागतो रणम् उपागम्याब्रवीद्राम मगस्तु भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विभस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्धः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यसनो मरुतो मनुः वायुर्वाहिनिः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्व सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डन् सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखयजुः सामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथि प्लवङ्गमः आतपे मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणां मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय भद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्ययादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामेकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतं तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्
नावसीदति राघव ओजस्विनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहु रावणं त्वं वधिष्यसि एवमुक्ता तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यां प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमात् सर्वयत्नेन महता वधे तस्य धृतो भवात् अधरविर्वदन् निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्रीसूर्यस्तवराजस्तोत्रम् ओम श्री सूर्यस्तवराजस्तोत्रस्य श्री वशिष्ठ ऋषिः अनुष्टुप् छन्दः श्री सूर्यो देवता सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः ओम रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाढमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृतम् ॐ विकर्तनो विवस्वाश्च मार्ताण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः शैव शुचिः सप्ताश्ववाहनः गभस्त्यहस्तो ब्रन्धस्य सर्वदेव नमस्कृतः एकविंशति इत्येषः स्तव इष्टः सदा मम श्रीः आरोग्यकरः शैव धनवृद्धि यशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः यः एतेन महाबाहो द्विसन्धिस्थिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः एकजप्यस्य होमस्य सन्ध्योपासनमेव च बलिमन्त्रो अर्घमन्त्रस्य धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र कृष्णतनयं तत्रैवान्तरधीयत साम्बुस्तवराजेन स्तुत्वा सप्ताश्ववाहनः भूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद् विमुक्तवान् ॐ विकर्तनाय नमः ॐ विवस्वानाय नमः ॐ मार्ताण्डाय नमः ॐ भास्कराय नमः ॐ रवये नमः ॐ लोकप्रकाशकाय नमः ॐ श्रीमते नमः ॐ लोकचक्षुषे नमः ॐ ग्रहेश्वराय नमः ॐ लोकसाक्षिण्ये नमः ॐ त्रिलोकेशाय नमः ॐ कर्ताय नमः ॐ हर्ताय नमः ॐ तमिस्रहाय नमः ॐ तपनाय नमः ॐ तापनाय नमः ॐ शुचये नमः ॐ सप्ताश्ववाहनाय नमः ॐ गभस्त्यहस्ताय नमः ॐ ब्रह्मणे नमः ॐ सर्वदेव नमस्कृताय नमः श्री आदित्यकवचम् उदयाचलमागत्य
वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहेश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धोग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तासु नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सिक्किणी गुरु पातु शिरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु मार्ताण्डो गलं पातु दिशाम्पतिः पादो ब्रन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पदे अयातयामं तं कश्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामि विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य दृष्टुमभ्यागतो रणम् उपागम्याब्रवीद्राम मगस्तु भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विभस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्धः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यसनो मरुतो मनुः वायुर्वाहिनिः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्
सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वसहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डन् सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखयजुः सामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथि प्लवङ्गमः आतपे मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणां मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय भद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामेकराभाय वहनये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव ओजस्वी नवैकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहु रावणं त्वं वधिष्यसि एवमुक्ता तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यां प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमात् सर्वयत्नेन महता वधे तस्य धृतो भवात् अथ रविर्वदन् निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्रीसूर्यस्तवराजस्तोत्रम् ॐ श्रीसूर्यस्तवराजस्तोत्रस्य श्रीवसिष्ठऋषिः अनुष्टुप् छन्दः श्रीसूर्यो देवता सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाढ्मी पुष्पसङ्काशं पद्मादिभिः अलङ्कृतम् ॐ विकर्तनो विवस्वाश्च मार्ताण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः
लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः शैव शुचिः सप्ताश्ववाहनः गभस्त्यहस्तो ब्रन्धस्य सर्वदेव नमस्कृतः एकविंशति इत्येष स्तव इष्टः सदा मम श्रीः आरोग्यकरः शैव धनवृद्धि यशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः यः एतेन महाबहु द्विसन्धिस्थिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः एकजप्यस्य होमस्य सन्ध्योपासनमेव च बलिमन्त्रो अर्घमन्त्रस्य धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः एवं उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र कृष्णतनयं तत्रैवान्तरधीयत साम्बुस्तवराजेन स्तुत्वा सप्ताश्ववाहनः भूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद् विमुक्तवान् ॐ विकर्तनाय नमः ॐ विवस्वानाय नमः ॐ मार्ताण्डाय नमः ॐ भास्कराय नमः ॐ रवये नमः ॐ लोकप्रकाशकाय नमः ॐ श्रीमते नमः ॐ लोकचक्षुषे नमः ॐ ग्रहेश्वराय नमः ॐ लोकसाक्षिण्ये नमः ॐ त्रिलोकेशाय नमः ॐ कर्ताय नमः ॐ हर्ताय नमः ॐ तमिस्रहाय नमः ॐ तपनाय नमः ॐ तापनाय नमः ॐ शुचये नमः ॐ सप्ताश्ववाहनाय नमः ॐ गभस्त्यहस्ताय नमः ॐ ब्रह्मणे नमः ॐ सर्वदेव नमस्कृताय नमः श्री आदित्यकवचम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपर्या भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहेश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तासु नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सिक्किणी गुरु पातु शिरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु मार्ताण्डु गलं पातु दिशाम्पतिः पादो ब्रन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पदे अयातयामं तं कश्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो
ज्ञानिदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामि विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नाः सूर्यलोकमवाप्नुयात् ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य दृष्टुमभ्यागतो रणम् उपागम्याब्रवीद्राम मगस्तु भगवान् ऋषिः राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विभस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगण लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्धः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यसनो मरुतो मनुः वायुर्वाहिनिः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वा सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डन् सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदे ऋखयजुः सामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथि प्लवङ्गमः आतवे मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणां मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय भद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामेकराभाय वह्नये विश्वकर्मणे
नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एषारभिः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव ओजस्वेन वैकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहु रावणं त्वां वधिष्यसि एवमुक्ता तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यां प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमात् सर्वयत्नेन महता वधे तस्य धृतो भवात् अधरविर्वदन् निरीक्ष रामं मुदितमना परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्रीसूर्यस्तवराजस्तोत्रम् ओम श्री सूर्यस्तवराजस्तोत्रस्य श्री वशिष्ठ ऋषिः अनुष्टुप् छन्दः श्री सूर्यो देवता सर्वपापक्षय पूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः ओम रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाढवी पुष्पसङ्काशं पद्मादिभिः अलङ्कृतम् ॐ विकर्तनो विवस्वाश्च मार्ताण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः शैव शुचिः सप्ताश्ववाहन गभस्त्यहस्तो ब्रन्धस्य सर्वदेव नमस्कृतः एकविंशति इत्येष स्तव इष्टः सदा मम श्रीः आरोग्यकरः शैव धनवृद्धि यशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः यः एतेन महाबाहु द्विसन्धिस्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः एकजप्यस्य होमस्य सन्ध्योपासनमेव च बलिमन्त्रो अर्घमन्त्रस्य धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र कृष्णतनयं तत्रैवान्तरधीयत साम्बुस्तवराजेन स्तुत्वा सप्ताश्ववाहनः भूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद् विमुक्तवान् ॐ विकर्तनाय नमः ॐ विवस्वानाय नमः ॐ मार्ताण्डाय नमः ॐ भास्कराय नमः ॐ रवये नमः ॐ लोकप्रकाशकाय नमः ॐ श्रीमते नमः
ॐ लोकचक्षुषे नमः। ॐ ग्रहेश्वराय नमः। ॐ लोकसाक्षिण्ये नमः। ॐ त्रिलोकेशाय नमः। ॐ कर्ताय नमः। ॐ हर्ताय नमः। ॐ तमिस्रहाय नमः। ॐ तपनाय नमः। ॐ तापनाय नमः। ॐ सुजये नमः। ॐ सप्तास्वाहनाय नमः। ॐ गभस्त्यहस्ताय नमः। ॐ ब्रह्मणे नमः। ॐ सर्वदेव नमस्कृताय नमः। श्री आदित्यकवचम् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपर्या भक्त्या वालखिल्यादिभिर्वृतम् देवासुरैः सदा वन्द्यम् ग्रहेश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशां सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तासु नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सिक्किणी गुरु पातु शिरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु स मार्ताण्डु गलं पातु दिशांपतिः पादो ब्रन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पदे अयातयामं तं कश्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामि विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य दृष्टुमभ्यागतो रणम् उपागम्याब्रवीद्राम मगस्तु भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं
देवासुरनमस्कृतां पूजयस्व विभस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यसनो मरुतो मनुः वायुर्वह्निः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्व सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डन् सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखयजुः सामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथि प्लवङ्गमः आतपे मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणां मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय भद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामेकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहु रावणं त्वं वधिष्यसि एवमुक्ता तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यां प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमात् सर्वयत्नेन महता वधे तस्य धृतो भवात् अधरविर्वदन् निरीक्ष रामं मुदितमना परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्री सूर्यस्तवराज स्तोत्रम्
श्री सूर्यस्तवराजस्तोत्रस्य श्री वशिष्ठ ऋषिः अनुष्टुप् छन्दः श्री सूर्यो देवता सर्वपापक्षय पूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ओम रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाढ्मी पुष्पसङ्काशं पद्मादिभिः अलङ्कृतम्। ओम विकर्तनो विवस्वाश्च मार्ताण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः शैव शुचिः सप्ताश्ववाहन गभस्त्यहस्तो ब्रन्धस्य सर्वदेव नमस्कृतः। एकविंशति इत्येष स्तव इष्टः सदा मम श्रीः आरोग्यकरः शैव धनवृद्धि यशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबहु द्विसन्धिस्थिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजप्यस्य होमस्य सन्ध्योपासनमेव च बलिमन्त्रो अर्घमन्त्रस्य धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवं उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र कृष्णतनयं तत्रैवान्तरधीयत। साम्बुस्तवराजेन स्तुत्वा सप्ताश्ववाहनः भूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद् विमुक्तवान्। ॐ विकर्तनाय नमः ॐ विवस्वानाय नमः ॐ मार्ताण्डाय नमः ॐ भास्कराय नमः ॐ रवये नमः ॐ लोकप्रकाशकाय नमः ॐ श्रीमते नमः ॐ लोकचक्षुषे नमः ॐ ग्रहेश्वराय नमः ॐ लोकसाक्षिण्ये नमः ॐ त्रिलोकेशाय नमः ॐ कर्ताय नमः ॐ हर्ताय नमः ॐ तमिस्रहाय नमः ॐ तपनाय नमः ॐ तापनाय नमः ॐ शुचये नमः ॐ सप्ताश्ववाहनाय नमः ॐ गभस्त्यहस्ताय नमः ॐ ब्रह्मणे नमः ॐ सर्वदेव नमस्कृताय नमः। श्री आदित्यकवचम् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपर्या भक्त्या वालखिल्यादिभिर्वृतम् देवासुरैः सदा वन्द्यं ग्रहेश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशां सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तासु नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सिक्किणी गुरु पातु शिरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु मार्ताण्डो
गलं पातु दिशां पतिः पादो बन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पदे अयातयामं तं कश्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामि विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्।